नमामि साई शङ्करम् अनेकनामधारिणं सनातनात्मदर्शकं विनोदविश्वपोषकं मनोविलासपूरकम् अनन्तप्रेमसागरम् अनन्तशान्तिदायकं निरन्तरं भजाम्यहं कृपाकरं प्रभाकरम् अखण्डविश्वनायकं प्रचण्डकार्यसाधकम् अचिन्त्यज्योतिरूपिणं दयादिभावप्रेरकम् सुधैर्यहस्तसूचकं प्रभावभावस्थावरं त्वमेव सर्वपालनं ममात्मशक्तिकारणम् सकलभक्तपालकं सदानुकूलकारकं विशालभावमूर्तिमं सुशीलसाई चिन्मयम् प्रवीणवीणवैनिकं प्रसाद सर्वरक्षकं सुधर्ममूर्तिराघवं सुपावनात्ममानुषम् सुरेश्वरं मुनीश्वरं महेश्वरं साईश्वरं विभूतिधारी सुन्दरं त्यजामि तं परात्परम् त्रिलोकपूज्यनायकं विनीतिभक्तपालकं सुनीतिप्रीतिदायकं विभूतिदानशङ्करम् प्रशान्तिवासी मोहकं सुशान्तिमार्गदर्शकं प्रकान्तिशोभितं मुखं सदा करोमि चिन्तनम् महागुणज्ञराघवं प्रसन्नरूपी माधवं परन्तु अद्य सायिनाम एकदेवरूपिणम् नमामि प्रतिनायकं स्मरामि शिर्डीपालकं सदा विधाता भाग्यतां त्वमेव साई सुन्दरम् त्वमेव साई सुन्दरम् त्वमेव साई सुन्दरम् ॐ शान्ति शान्ति शान्तिः समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु। शान्ति शान्ति।